योग्यः निर्णयः। पूर्वं गौतमीनदीतीरे धनगुप्तः नाम निर्धनः निवसति स्म। धनसम्पादनार्थं तेन विविधाः प्रयत्नाः कृताः, किन्तु ते सर्वे असफलाः। अतः सः नितरां निराशः सन् आत्महत्यया इहलोकव्यवहारं समापयितुम् इच्छन् कस्याञ्चित् नद्यां पतितवान्। तत्समये तेन मार्गेण गच्छन् कश्चन सन्न्यासी तं दृष्ट्वा करुणां प्राप्य झटिति नदीम् अवतीर्य तरन् गत्वा तं रक्षितवान्। किमर्थम् एवं मरणार्थं प्रयत्नः क्रियते भवता? किं कष्टं भवतः? आत्महत्या पापाय इति किं भवान् न जानाति? इति पृष्टवान् च। तदा धनगुप्तः, आत्महत्या पापाय इति अहं जानामि, किन्तु जीवनार्थं यस्य मार्गः एव नास्ति तस्य जीवनात् को वा लाभः? अतः मया आत्महत्यासङ्कल्पः कृतः आसीत्, किन्तु सः भगवतः प्रियः न आसीत् इति मन्ये। अतः भगवान् भवद्वारा मां रक्षितवान्। ततः मम जीवने पुनरपि कष्टम् आपतितम् इति खेदेन अवदत्। तदा सन्न्यासी तस्मै एकं तायकं दत्त्वा, भोः, अलं चिन्तया, एतद्धृतं चेत् भवान् धनिकत्वं प्राप्स्यति, ततः भवतः समस्या परिहृता स्यात् इति उक्त्वा ततः निर्गतवान्। सन्न्यासिना दत्तस्य तायकस्य प्रभावतः उत दैवानुग्रहकारणतः अथवा आत्मविश्वासस्य कारणतः इति तु न ज्ञायते, धनगुप्तः धनसम्पादनम् आरब्धवान्। सर्वत्र लाभं प्राप्य प्रभूतं धनं सम्पाद्य सः अल्पे एव काले महाधनिकः जातः। योग्या कन्या तेन परिणीता, पुत्रः अपि जातः। निश्चिन्ततया तस्य दिनानि यापितानि भवन्ति स्म। तस्य कृषिः, वाणिज्यं, वाहनानि, धनम् इत्यादीनि महता प्रमाणेन आसन्। अतः सः एतस्य सर्वस्य परिशीलनार्थं धर्मदेवनामकम् एकं सहायकं स्वीकृतवान्। दौर्भाग्यवशात् धनिकस्य पत्नी दिवङ्गता। ततः केषाञ्चित् मासानाम् अनन्तरं धनिकः अपि अस्वस्थः जातः। मम मरणं सन्निहितम् इति अवगत्य धनिकः ग्रामप्रमुखान् मेलयित्वा एकं मरणशासनं लेखितवान्। तत्र तेन एवं लिखितम्, मम मरणानन्तरं मदीयः सहायकः धर्मदेवः सम्पत्तिभूम्यादीनां रक्षणं करिष्यति। यदा मम पुत्रः प्राप्तवयस्कः भविष्यति तदा धर्मदेवः आत्मना यत् इष्यते तत् मत्पुत्राय दत्त्वा अवशिष्टं स्वयं स्वीकर्तुम् अर्हति इति। एतत् मरणशासनं पठित्वा ग्रामज्येष्ठाः आश्चर्यं प्राप्तवन्तः। धर्मदेवः तु नितरां सन्तुष्टः। सः चिन्तितवान् यत् मरणकाले मम स्वामिनः मतिभ्रमः जातः स्यात् इति। ततः सप्ताहाभ्यन्तरे धनगुप्तः इहलोकव्यापारं समापितवान्। धर्मदेवः धनगुप्तपुत्रस्य पोषणे कामपि न्यूनतां न कृतवान्। योग्यां विद्याभ्यासव्यवस्थां कृत्वा उत्तमां संस्कारान् अपि दत्तवान् सः। तस्य चिन्तनम् आसीत्, धनगुप्तपुत्राय मया धनं व्ययीक्रियते चेत्, तस्य विकासार्थं प्रयत्नः क्रियते चेत् च सर्वे मम प्रशंसां कुर्वन्ति। धनगुप्तस्य मरणशासनं मदनुकूलम् एव अस्ति इत्यतः एषा सम्पत्तिः मदधीना एव भविष्यति इति तु निश्चितम्। यदि धनगुप्तपुत्रः कथञ्चित् दुष्टः भवेत् तर्हि सः प्रौढत्वप्राप्तेः अनन्तरं बलप्रयोगेण सम्पत्तिं स्वायत्तीकर्तुं प्रयत्नं कुर्यात्। अतः सः उत्तमः जनः भविष्यति चेदेव मम लाभः इति। प्रौढत्वं प्राप्तवान् धनगुप्तपुत्रः कदाचित् धर्मदेवम् उक्तवान्,
पित्रा यथा सूचितं तथा सम्पत्तिं मह्यम् अर्पयतु इति। धर्मदेवः एतं तायकं तस्मै दत्त्वा एतस्य साहाय्येन एव भवतः पिता एतत् सर्वं सम्पादितवान्। अतः पैतृकसम्पत्तिरूपेण एतद् भवान् स्वीकरोतु, अवशिष्टं सर्वं ममैव इति उक्तवान्। एतत्तु अन्याय्यम्। मम पितुः समग्रसम्पत्तेः उत्तराधिकारी भवान् कथं भवितुम् अर्हति? अहं खलु पैतृकसम्पत्तेः उत्तराधिकारी इति अपृच्छत् धनगुप्तपुत्रः। भवतः पित्रा मरणशासने यथा लिखितं तथा मया कृतम्। अहं यावत् दातुम् इच्छामि तावत् ददामि। पश्यतु, भवान् एव भवतः पित्रा लिखितं मरणपत्रम् इति उक्त्वा मरणपत्रं दर्शितवान्। धर्मदेवतः पितुः मरणपत्रं प्राप्य धनगुप्तपुत्रः ग्रामाधिकारिणः समीपं गतवान्। प्रवृत्तं सर्वम् उक्त्वा न्याय्या पैतृकी सम्पत्तिः मया यथा प्राप्येत तथा उपक्रियताम् इति प्रार्थितवान्। ग्रामाधिकारी मरणशासनं जागरूकतया पठित्वा धर्मदेवम् आनाय्य किं भोः, एषः प्रौढत्वं प्राप्तवान् अस्ति। एतेन या पितृकसम्पत्तिः प्राप्तव्या सा भवता कुतः न दीयते इति अपृच्छत्। मया न दीयते इति कदापि न उक्तम्। मरणपत्रे यथा लिखितं तथैव आचरितं मया। तायकस्य आधारेण धनगुप्तवर्यः प्रभूतं धनं सम्पादितवान्। अतः पवित्रं तदेव तस्मै दत्तं मया। यत् इष्यते तद् दातुं मम अधिकारः अस्ति एव इति अवदत् धर्मदेवः। ऋते तायकात् अवशिष्टं सर्वम् इष्यते खलु भवता इति अपृच्छत् ग्रामाधिकारी। आम्, तायकं तु धनगुप्तपुत्रीयम्, अवशिष्टं मया इष्यते एव इति ससन्तोषम् उक्तवान् धर्मदेवः। युक्तमेतत्, भवान् तत् तायकमात्रं स्वीकरोतु। यत् इष्यते तद् दातव्यम् इति मरणपत्रे स्पष्टं लिखितम् अस्ति। तदनुगुणं व्यवहरणं भवता अङ्गीकृतम्। भवता तावत् तायकात् ऋते सर्वम् इष्यते। अतः तत्सर्वं भवता धनगुप्तपुत्राय दातव्यम्। एषः एव मरणपत्रस्य आशयः इति निर्णयं श्रावितवान् ग्रामप्रमुखः। धर्मदेवस्य मुखं विच्छायं जातम्। मृत्युपत्रं पुनः पठितं तेन। तत्रत्यवाक्यानां तात्पर्यम् एव अपि भवितुम् अर्हति इति अवगतवान् सः। अतः अनन्यगतिकया समग्रां सम्पत्तिं धनगुप्तपुत्राय दत्त्वा देशान्तरं गतवान् सः। कथा समाप्ता।